नमस्कार, आप देख रहे हैं मंत्रवाणी, आपके अपने पसंदीदा वीडियो मंच यूट्यूब पर। आज हम प्रस्तुत कर रहे हैं माता लक्ष्मी का एक अत्यंत प्रभावशाली धन आकर्षक मंत्र। पद्मानने पद्म पद्माक्षमी पद्म संभवे तन्मे भजसी पद्माश्च येन सौख्यम लभाम्यहम्। यह मंत्र माँ लक्ष्मी को समर्पित है, जो हर प्रकार के वैभव, अन्न, धन और सौभाग्य की अधिष्ठात्री देवी हैं। इस मंत्र में साधक माता लक्ष्मी से प्रार्थना करता है, हे कमलमुखी, कमल नेत्रों वाली, कमल से उत्पन्न लक्ष्मी माता, आप मुझ पर कृपा करें जिससे मुझे स्थायी सुख और समृद्धि प्राप्त हो। यह मंत्र केवल धन संपत्ति के लिए नहीं, बल्कि मन की शांति, परिवार की वृद्धि और जीवन में स्थिरता देने वाला है। जब इसे स्फटिक माला से 108 बार जपा जाता है तो घर में अन्न, धन और सौभाग्य का स्थायी निवास होता है। मंत्र जाप करने से पहले कुछ नियमों का पालन आवश्यक है। स्नान कर स्वच्छ वस्त्र धारण करें। माता लक्ष्मी का चित्र या प्रतिमा के सामने दीपक जलाएं। स्फटिक या कमल के बीज की माला से जाप करें। पूर्व दिशा की ओर मुख करके बैठें। मन को शांत रखें और लक्ष्मी जी का ध्यान करते हुए जाप आरंभ करें। इस मंत्र का जाप करने का शुभ समय शुक्रवार पूर्णिमा या अगहन मास की संध्या काल में इस मंत्र का जाप विशेष फलदायी होता है। इस मंत्र का फल है, घर में सदैव अन्न की कमी नहीं रहती, धन प्रवाह में स्थिरता आती है, व्यापार में वृद्धि होती है और मानसिक शांति और सौभाग्य बढ़ता है। माता लक्ष्मी केवल धन की देवी नहीं है, ये दया, सौंदर्य, करुणा और शुद्धता की मूर्ति हैं। जब आप इस मंत्र का जाप करते हैं तो ध्यान रखें कि आपकी भावना शुद्ध और आभारपूर्ण हो। मंत्र की शक्ति तभी प्रकट होती है जब हृदय में श्रद्धा और प्रेम हो। अब हम आरंभ करते हैं माता लक्ष्मी का यह मंत्र जाप। पद्माननी पद्म पद्माक्षमी पद्म संभवे तन्मे भजसी पद्माच्छेन सौख्यं लभाम्यहम्। पद्माननी पद्म पद्माक्षमी पद्म संभवे तन्मे भजसी पद्माच्छेन सौख्यं लभाम्यहम्। पद्माननी पद्म पद्माक्षमी पद्म संभवे तन्मे भजसी पद्माच्छेन सौख्यं लभाम्यहम्। पद्माननी पद्म पद्माक्षमी पद्म संभवे तन्मे भजसी पद्माच्छेन सौख्यं लभाम्यहम्। पद्माननी पद्म पद्माक्षमी पद्म संभवे तन्मे भजसी पद्माच्छेन सौख्यं लभाम्यहम्। पद्माननी पद्म पद्माक्षमी पद्म संभवे तन्मे भजसी पद्माच्छेन सौख्यं लभाम्यहम्। पद्माननी पद्म पद्माक्षमी पद्म संभवे तन्मे भजसी पद्माच्छेन सौख्यं लभाम्यहम्। पद्माननी पद्म पद्माक्षमी पद्म संभवे तन्मे भजसी पद्माच्छेन सौख्यं लभाम्यहम्। पद्माननी पद्म पद्माक्षमी पद्म संभवे तन्मे भजसी पद्माच्छेन सौख्यं लभाम्यहम्। पद्माननी पद्म पद्माक्षमी पद्म संभवे तन्मे भजसी पद्माच्छेन सौख्यं लभाम्यहम्। पद्माननी पद्म पद्माक्षमी। पद्मसम्भवे तन्मे भजसि पद्माच्छेन सौख्यं लभाम्यहम्। पद्मानमि पद्मपद्माच्छमि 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 पद्मसम्भवे तन्मे भजसि पद्माच्छेन सौख्यं लभाम्यहम्। पद्माननी पद्मपद्माच्छमि पद्मसम्भवे तन्मे भजसि। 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 पद्माच्छेन सौख्यं लभाम्यहम्। पद्माननी पद्मपद्माच्छमि पद्मसम्भवे तन्मे भजसि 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 पद्माच्छेन सौख्यं लभाम्यहम्। पद्माननी पद्मपद्माच्छमि। पद्मसम्भवे तन्मे भजसि पद्माच्छेन सौख्यं लभाम्यहम्। पद्माननी पद्मपद्माच्छमि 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 पद्मसम्भवे तन्मे भजसि पद्माच्छेन सौख्यं लभाम्यहम्। पद्मानमि पद्मपद्माच्छमि। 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 पद्मसम्भवे तन्मे भजसि पद्माच्छेन सौख्यं लभाम्यहम्। मंत्र जाप पूर्ण होने पर माता लक्ष्मी से प्रार्थना करें, हे महालक्ष्मी, मेरे घर में सदैव अन्न, धन और सौभाग्य का निवास बना रहे। मेरे परिवार में सुख, शांति और प्रेम बना रहे। अगर आप रोज़ाना इस मंत्र का 108 बार जप करते हैं तो निश्चित रूप से माँ लक्ष्मी की कृपा आपके जीवन में स्थायी रूप से बनी रहती है। आप जुड़े रहें मंत्रवाणी के साथ, जहाँ हर मंत्र एक शक्ति है। जय माँ लक्ष्मी।